ततो युद्ध परिश्रान्तम् समरे चिन्तया स्थितम् रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवदैत्य समागम्य द्रष्टुमव्यागतोरणम् उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यम् अक्षय्यं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्दं समुद्यतं देवासुरनमस्कृतं पूजयस्व विवस्वन्दं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येषः तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्माश विष्णुश्च शिवस्कन्द प्रजापतिः महेन्द्रो धनधः कालो यमः सोमो यमापतिः पितरो बसवः साद्य ह्यश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगपूषा कभस्तिमान् सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्ची सप्तशक्तिर्मरीचिमान् तिमिरोन्मदनः शम्भुः द्रष्टा मार्ताण्डहंसुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्गः शिशिरनाशनः व्योमनादस्तमोपेदी ऋग्यजुस्सामपारगः घनवृष्टिरवां मित्रो विन्ध्यवीदिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेज रक्त सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पदये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाय चुदेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोज्ञाय हिमग्नाय शत्रुघ्नायामितात्मने कृतज्ञाय देवाय ज्योतिषां पदये नमः
समीकराभाय वन्नये विश्वकर्मणे नमस्तोमभिनिघ्नाय ऋषये लोकसाक्षिणे नाशयद्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपद्येष वर्षत्येष तपस्तिभिः येष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः येष एवाग्निहोत्रं च फलं शैवाग्निहोत्रिणां वेदाश्च घृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः येन मावत्सु कृच्छ्रेषु कान्तारेषु पयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्यो जगाम च यदागतम् एतत् श्रुत्वा महातेज नष्टशोको भवत्तदा तारयामास सुप्रीतो राघव प्रयदात्मवान् आदित्यं प्रेक्ष्य जप्त्वात् परं हर्षमवाप्तवान् त्रिराशम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागतम् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अदरविरवदन् निरीक्ष्य रामं मुदितमनाः परमं प्रकृष्यमाणः निशिचरपति संक्षयं विदित्वा सुरगणमध्यगतो वजस्त्वरेति बाणो भास्करमार्ताण्ड षण्डरश्मे दिवाकर आयुरारोग्यमैश्वर्यं श्रियं पुत्रांश देहि मे